इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेश चन्द शर्मा। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य उत्तरप्रदेशस्य गोरखपुर नगरस्य यात्रां विधास्यति, यत्र प्रायशः 10,000 कोटि व्ययेन निर्मिताः प्रमुखाः विकास परियोजनाः राष्ट्राय समर्पयिष्यति। नवदेहल्याः हैदराबाद भवने गतदिने रूसदेशीयः राष्ट्रपतिः व्लादिमीर पुतिनः प्रधानमन्त्रिणा नरेन्द्र मोदिना समं मेलनं कृतवान्। केन्द्रीयः गृहमन्त्री अमितशाह प्रोक्तवान् यत् नागालैण्डे शनिवासरे विहितायाः दुर्भाग्यपूर्णघटनायाः अन्वेषणाय विशेषं निरीक्षणदलं संघटितम्। अपि च राष्ट्रव्यापि सूच्यौषध प्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 60,28,000,000 कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य राष्ट्रं ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य उत्तरप्रदेशस्य गोरखपुर नगरस्य यात्रां विधास्यति, यत्र प्रायशः 10,000 कोटि व्ययेन निर्मिताः प्रमुखाः विकास परियोजनाः राष्ट्राय समर्पयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी एतद् यात्रान्तर्गतं उर्वरक संयंत्रस्य भारतीय आयुर्विज्ञान अनुसन्धान परिषदश्च क्षेत्रीय केन्द्र भवनस्य उद्घाटनं विधास्यति। यात्रामभिलक्ष्य ट्वीट माध्यमेन नरेन्द्र मोदी प्रोक्तवान् यत् अद्यतनीयः दिवसः उत्तरप्रदेशाय विशेषतः पूर्वांचलक्षेत्राय च विशेषो वर्तते। असौ प्रोक्तवान् यत् गोरखपुरे उर्वरक संयंत्रस्य पुनः संचालनेन क्षेत्रे नैकाः वृत्यवसराः उत्पादयिष्यन्ते। प्रधानमन्त्री अग्रे प्रोक्तवान् यत् गोरखपुरस्थस्य एम्स इत्यस्य आयुर्विज्ञान संस्थानस्य निर्माणेन राज्ये स्वास्थ्यक्षेत्रीया आधारभूत संरचना सुदृढा भविष्यति। उत्तरप्रदेशे बहुमुखी विकासाय प्रधानमन्त्रिणा उत्तरप्रदेश शासनं बहु प्रशंसितम्। प्रोक्तवान् यत् विगतेष् चतुर्ष् वर्षेष् राज्ये प्रशंसनीयानि विकास कार्याणि सम्पन्नानि। अवधेयास्पदं यत् गोरखपुरे उर्वरक संयंत्रस्य आयुर्विज्ञान संस्थानस्य च आधारशिला 5 वर्षपूर्वं प्रधानमन्त्रिणा नरेन्द्र मोदिना एव स्थापिता आसीत्। नवदेहल्याः हैदराबाद भवने गतदिने रूसदेशीयः राष्ट्रपतिः व्लादिमीर पुतिनः प्रधानमन्त्रिणा नरेन्द्र मोदिना समं मेलनं कृतवान्। स्वीये प्रथमे वक्तव्ये प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् कोविड महामार्याः अनन्तरमपि भारतस्य विशेष रणनीतिक सहभागित्व सम्बन्धाः रूसदेशेन सततं सुदृढीभूताः। असौ प्रोक्तवान् यत् उभयोः देशयोः मध्ये सहयोग भावना संवेदनशीलता च अनवरतं प्रवर्तते। प्रधानमन्त्री विज्ञापितवान् यत् उभयोः देशयोः रक्षामन्त्रिणोः विदेशमन्त्रिणोश्च मध्ये सम्पन्ना द्विपक्षीया वार्ता व्यावहारिक सहयोग दिशि महत्वपूर्णां भूमिकां सन्धारयति। केन्द्रीयः गृहमन्त्री अमितशाह प्रोक्तवान् यत् नागालैण्डे शनिवासरे विहितायाः दुर्भाग्यपूर्णघटनायाः अन्वेषणाय विशेषं निरीक्षणदलं संघटितम्। केन्द्रीयः गृहमन्त्री अमितशाह गतदिने प्रथमे लोकसभायां तदनन्तरं राज्यसभायां च वक्तव्यं दत्तवान्। स्वीये वक्तव्ये अमितशाह संसूचितवान् यत् नागालैण्डे संघटितम् एतद्दलं मासानन्तरं प्रतिवेदनं प्रस्तोष्यति। श्री अमितशाह प्रोक्तवान् यत् भारतशासनम् एताम् घटनामभिलक्ष्य गभीरं शोकं प्रकटयति, मृतकजनेभ्यः परिवारेभ्यश्च शोकसंवेदनाः प्रकटयति च। राष्ट्रव्यापि सूच्यौषध प्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 60,28,000,000 कोरोना प्रतिरोधी सूच्यौषधानि प्रदत्तानि सन्ति। केन्द्रीय स्वास्थ्य मन्त्री डॉ मनसुख मांडविया ट्वीट माध्यमेन देशस्य 85% पात्रजनेभ्य सूच्यौषध प्रदानाय देशवासिभ्य वर्धापनानि दत्तवान् इति वार्ता।